श्री गोपाल सहस्रनामस्तोत्रम्। अथ ध्यानम्। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपास्त्री परिवेष्टितो विजयते गोपालचूडामणिः। फुल्लन्दीवरकान्ति मिन्दुवदनं वरहावतं साप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरम्। गोपीनां नयनोत्पलार्जिततनुं गोगोपसङ्घावृतं गोविन्दं कळवेणुवादनपरं दिव्याङ्गभूषं भजे। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतो मुखः। आदिकर्ता महाकर्ता महाकालप्रतापवन जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः। मत्स्यो भीमः कूर्भर्ता हर्ता वाराहमूर्तिमान नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः सर्वरी प्रियकारकः कमलामुखलोलाख्यः पुण्डरीक स्वभावः। दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः काळिन्दी प्रेमपूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्य भञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः। गजगामी गजोद्धारी कामी कामकळनिधिः कळङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः। कालाकारः कृपाकारः कोकिलाश्वरभूषणः। रामो नीलम्बरो देवो हरिदुर्मदमर्दनः। सहस्राक्ष पुरीभेत्ता महामारि विनाशनः। शिवः शिवतमो वेत्ता वळाराति प्रपूजकः। कुमारी वरदायी च वरेण्यो मीनकेतनः। नरो नारायणो धीरो राधापति रुदारधीः। श्रीपति श्रीनिधिः श्रीमान् मापति प्रतिराजः। वृन्दपतिः कुलग्रामी धामी ब्रह्म सनातनः। रेवती रमणो राम चञ्चलाश्चरुलोचनः। रामायण शरीरोऽयं रामि राम श्रियपतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधयिता राधि राधा चित्त प्रमोदकः। राधा राति सुखोपेतो राधा मोहन तत्परः। राधा वशी करो राधा हृदयाम्बुज षट्पदः। राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः। राधा सञ्जात सम्प्रीतो राधा काम फलप्रदः। वृन्दपतिः कोशनिधिः कोकशोकविनाशकः। चन्द्रपतिश्चन्द्रपति चण्डकोदण्डभञ्जनः। रामो दाशरथी रामो भृगुवंशसमुद्भवः। आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः। वृषभानुर्भवो भावः काश्यपिः करुणानिधिः। कोलाहलो हलिहाली हेली हलधरप्रियः। राधामुखाब्जमार्तण्डो भास्करो रविजो विधुः। विधिर्विधाता वरुणो वारुणो वारुणिप्रियः। रोहिणी हृदयानन्दी वसुदेवात्मजो बली। नीलाम्बरो रोहिणेयो जरासन्धवधो मलः। नागो नवाम्बो विरुदो वीरहा वरदो बली। गोपथो विजयी विद्वान् शिपिविष्टः सनातनः। परशुरामवचोग्राही वरग्राही शृगालः। दमघोषोपदेष्टा च रथग्राही सुदर्शनः। वीरपत्नी यशस्त्राता जराव्याधिविघातकः। द्वारकावासतत्त्वज्ञो भूतासनवरप्रदः। यमुना वेगसंहारी नीलाम्बरधरः प्रभुः। विभुः सरासनो धन्वी गणेशो गणनायकः। लक्ष्मणो लक्षणो लक्ष्यो रक्ष्यो वंशविनाशनः। वामनो वामनीभूतो वामनो वामनारोहः। यशोदानन्दनः कर्ता जमलार्जुनमुक्तिदाः। उल्लूखली महामानी दामबद्धा वैसमी। भक्तानुकारी भगवान् केशवो जलधारकः। केशिहा मधुहा मोही वृषासुरविघातकः। अघासुरविनाशी च पूतना मुख्यदायकः। कुबुजा विनोदि भगवान् कंसमृत्युर्महामखी। अश्वमेधो वाजपेयो गोमेधो नरमेधवान्। कन्दर्प कोटिलावण्य चन्द्रकोटि सुशीतलः। रविकोटि प्रतीकाशो वायुकोटि महाबलः। ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः। कमली कमलाख्यश्च कमलामुखलोलुपाः। कमलाव्रतधारी च कमलाभः पुरन्दरः। सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः। तारकारिः सुरत्राता मारीच क्षोभकारकः। विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः। लङ्काधिपकुलध्वंसी विभीषणवरप्रदः। सीतानन्दकरो रामो वीरो वारिधिबन्धनः। खरदूषणसंहारी साकेतपुरवासनः। चन्द्रावलीपतिः कुलः केशी कंसवधोमरः। माधवो मधुहा माध्वी माध्विको माधवो मधुः। मुञ्जाटवीगाहमानो धेनुकारीर्धरात्मजः। वंशीवटविहारी च गोवर्धनवनाश्रयः। तथा ताळवनोद्देशी भाण्डीरवनशङ्खः। तृणावर्तकृपाकारी वृषभानुसुतापतिः। राधा प्राणशमो राधा वदनाब्जमधोव्रतः। गोपीरञ्जन दैवज्ञो लीलाकमलपूजिताः। क्रीडाकमलसन्दोः गोपिका प्रीतिरञ्जनाः। रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः। कामः कामारिभक्तोऽयं पुराणपुरुषः कविः। नारदो देवलो भीमो बालो बालमुखाम्बुजः। अम्बुजो ब्रह्मसाक्षी च जोगी दत्तवरो मुनिः। वृषभः पर्वतो ग्रामो नदी पवनवल्लभः। पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषिताः। गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही। गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः। यादविन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी। भ्रमरः कुन्तला कुन्ती सुतरक्षी महामखी। यमुना वरदाता च कश्यपस्य वरप्रदः। शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः। पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः। फाल्गुनः फाल्गुनसखो विराधवधकारकाः। रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्कराः। कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः। अङ्कुशो भूसुरो भामो भामको भ्रामको हरिः। सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः। प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः। महाधनो महावीरो। वनमाली विभूषणः। तुलसीदामशोभाढ्य जालन्धरविनाशनः। शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः। रविस्तमोहावह्निश्च बाणवो बडवानलः। दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः। गोपीनाथो महीनाथो वृन्दानाथो विरोधकः। प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः। गङ्गा च जमुनारूपो गोदावित्रवती तथा। कावेरी नर्मदा तापी गण्डकी सरजूस्तथा। राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः। सुधामयोऽमृतमयो योगिनी वल्लभः शिवः। बुद्धो बुद्धिमतां श्रेष्ठो विष्णोर्जिष्णुः शचीपतिः। वंशी वंशधरो लोको विलोको मोहनाशनः। रवरावो रवो रावो बालो बालवलाहकः। शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः। पारदः पावनो हंसो हंसारूढो जगत्पतिः। मोहिनी मोहनो मायी महामायो महामखी। वृषो वृषाकपिः कालः काली दमनकारकः। कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः। कोमलो वारुणो राजा जलजो जलधारकः। हारकः सर्वपापघ्नः परमेष्ठि पितामहः। खड्गधारी कृपाकारी राधारमण सुन्दरः। द्वादशारण्यसम्भोगी शेषनागफणालयः। कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः। हरिर्हरो नरो नारो नरोत्तम ईशुप्रियः। गोपाली चित्तहर्ता च कर्ता संसारतारकः। आदिदेवो महादेवो गौरीगुरुरनाश्रयः। साधुर्माधुर्विधुर्धाता त्राता क्रूरपरायणः। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः। वनं वाणी वनाध्यक्षो महावन्द्यो महामुनिः। स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः। गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः। वर्धन्यो वर्धनो वर्धि वर्धिष्णु सुमुखप्रियः। वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः। गोपालरमणी भर्ता साम्बकुष्ठविनाशकः। रुक्मिणी हरणः प्रेम प्रेमी चन्द्रावळीपतिः। फणिपतिः। श्रीकर्ता विश्वभर्ता च नरो नारायण बळि। गणो गणपतिश्चैव दत्तात्रेयो महामुनिः। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः। स्वश्रेयंसं शिवं भद्रं भावुकं भविकं शुभम्। शुभात्माकः शुभः शास्ता प्रशास्ता मेघनादः। ब्रह्मण्या देवो दीनानामुद्धारकरणक्षमः। कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः। कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः। नन्दो नन्दी महानन्दी मादिमादनकः किळि। मिळि हिळि गिळि गोळि गोळ गोळा ळयो गुळि। गुग्गुळि मारकी साक्षी बटः पिप्पलकः कृती। म्लेच्छः काळहर्ता च यशोदा यश एव च। अच्युतः केशवो विष्णुर्हरि सत्यो जनार्दनः। हंसो नारायणो लीलो नीलो भक्तिपरायणः। जानकी वल्लभो रामो विरामो विघ्ननाशनः। सहस्रांशुर्महाभानु वीरबाहुर्महोदधिः। समुद्रो क्षीरकूपारः पारावारः सरित्पतिः। गोकुलानन्दकारी च प्रतिज्ञा परिपालकः। सदा रामः कृपा रामो महारामो धनुर्धरः। पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः। कम्बळाश्वतरो रामो रामायण प्रवर्तकः। द्यौर्दिवो दिवसो दिव्यो भव्यो भाविभयापः। पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान्। विलासी साहसी सर्वी गर्वी गर्वितलोचनः। मुरारीर्लोकधर्मज्ञो जीवनो जीवनान्तकः। यमो यमादिर्जमनो जामी जामविधायकः। वंशूली पांशुली पांशुः पाण्डुरर्जुनवल्लभः। ललिता चन्द्रिका माळी माळा माळाम्बुजाश्रयः। अम्बुजाख्यो महायक्षो दक्षश्चिन्तामणिः प्रभुः। मणिर्दिनमणिश्चैव केदारो बदरीश्रयः। बदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः। अमरारिनिहन्ता च सुधा सिन्धुर्विधूदयः। चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः। श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः। श्रीपतिः पुण्डरीकाख्यः पद्मनाभो जगत्पतिः। वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः। नारायणः परं धाम देवदेवो महेश्वरः। चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः। भगवान् सर्वभूतेशो गोपालः सर्वपालकः। अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः। निराधारो निराकारो निराभासो निराश्रयः। पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः। क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः। विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः। देवकी गर्भसम्भूतो यशोदावत्सलो हरिः। शिवः शङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः। अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः। निर्वाणनायको नित्यो नीलजीमूतसन्निभः। कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः। ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः। नन्दगोपकुमारार्ज्यो नवनीतासनः प्रभुः। पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः। अनिरुद्धश्चक्ररथः सार्ङ्गपाणिश्चतुर्भुजः। गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः। वृन्दावनचरः शौरीर्वेणुवाद्यविशारदः। तृणावर्तान्तको भीमो साहसो बहुविक्रमः। शकटासुरसंहारी बकासुरविनाशनः। धेनुकासुरसंहारी पूतनारिर्नृकेसरी। पितामहो गुरुः साक्षात् प्रत्यगात्मा सदाशिवः। अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः। धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः। अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवतागुरुः। क्षीराब्धिशयनो धाता लक्ष्मीवां लक्ष्मणाग्रजः। धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः। लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः। कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः। मन्दस्मिताननो गोपो गोपिकापरिवेष्टितः। फुल्लारविन्दनयनश्चाणुरान्ध्र निषूदनः। इन्दीवरदलश्यामो बर्हि बर्हावतंसकः। मुरलीनिनदाह्लादो दिव्यामाल्याम्बराश्रयः। शुकपोलजुगः शुभ्रूजुगलः सुलटाटकः। कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः। पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः। कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः। किरीटकुण्डलधरः कटकाङ्गदमण्डितः। मुद्रिकाभरणोपेतः कटिसूत्रविराजितः। मञ्जीररञ्जितपदः सर्वाभरणभूषितः। विन्यस्तपादजुगलो दिव्यमङ्गलविग्रहः। गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः। समस्तजगदानन्दः सुन्दरो लोकनन्दनः। यमुनातीरसञ्चारी राधामन्मथवैभवः। गोपनारी प्रियो दान्तो गोपीवस्त्रापहारकः। शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम्। सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः। नरकासुरहारी च। मुरारीर्बैरिमर्दनः। आदितेयप्रियो दैत्य भीकरश्चन्दुशेखरः। जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः। पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः। रुक्मिणीरमणः सत्यभामा जाम्बवति प्रियः। मित्रविन्दानाग्नजीति लक्ष्मणाशमुपासितः। सुधाकरकुले जातो नन्तप्रबलविक्रमः। सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः। भद्रासूर्यसुतानाथो लीलामानुषविग्रहः। सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकाः। वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः। गोवर्धनधरो नाथः सर्वजीवदयापरः। मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः। सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः। सर्वगुण्यैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः। महानुभावः कैवल्य दायको लोकनायकः। आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः। असमानः समस्तात्मा शरणागतवत्सलः। उत्पत्तिस्थितिसंहार कारणं सर्वकारणम्। गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः। विश्वक्षेणः सत्यसन्धः सत्यवान् सत्यविक्रमः। सत्यव्रतः सत्यसंयः सर्वधर्मपरायणः। आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः। कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः। भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः। दमघोष सुतद्वेषि बाणबाहुविखण्डनः। भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनासनः। कौन्तेय प्रियबन्धुश्च पार्थस्यन्दन सारथिः। नारसिंहो महावीरः स्तम्भजातो महाबलः। प्रह्लाद वरदः सत्यो देवपूज्यो भयङ्करः। उपेन्द्र इन्द्रवरजो वामनो बलिबन्धनः। गजेन्द्र वरदः स्वामी सर्वदेव नमस्कृतः। शेषपर्यङ्कशयनो वैनतेयरथो जयी। अव्याहत बलैश्वर्य सम्पन्नः पूर्णमानसः। जोगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः। योगिहृत्पङ्कजावासो योगमाया समन्वितः। नादबिन्दुकलातीत चतुर्वर्गफलप्रदः। सुषुम्ना मार्गसञ्चारी देहशान्तर संस्थितः। देहेन्द्रिय मनः प्राण साक्षी चेतः प्रसादकः। सूक्ष्मः सर्वगतो देहि ज्ञानदर्पण गोचरः। तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः। ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः। श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। समस्तभुवनाधारः समस्तप्राणरक्षकः। समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः। नित्यश्च वो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः। व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः। पूर्णानन्दघनीभूतो गोपवेशधरो हरिः। कलाप कुसुमश्यामः कोमलः सन्तविग्रहः। गोपङ्गनामृतोऽनन्तो वृन्दावन समाश्रयः। वेणुवादरतः श्रेष्ठो देवानां हितकारकः। बालक्रीडाशमाशक्तो नवनीतस्य तस्करः। गोपाल कामिनी जार चोरजार शिखामणिः। परं ज्योतिः पराकाशः परावासः परिस्फुटः। अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः। सप्तकोटि महामन्त्र शेखरो देवशेखरः। विज्ञान ज्ञान संधान तेजोराशिर्जगत्पतिः। भक्तलोक प्रसन्नात्मा भक्तमन्दार विग्रहः। भक्तदारिद्र्य दमनो भक्तानां प्रीतिदायकः। भक्ताधीनमनाः पूज्य भक्तलोकशिवङ्करः। भक्ताभीष्टप्रदः सर्व भक्ताघौघनिकृन्तनः। अपार करुणा सिन्धुर्भगवान् भक्ततत्परः। इति श्रीराधिकानाथ नाम सहस्रकीर्तनम्। स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरं महारोगनिवारणं। ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परद्वेषशमन्वितं। मानसं वाचिकं कायं यत्पापं पापसंभवं। सहस्रनाम पठनात् सर्वं नश्यति तत्क्षणात्। महादारिद्र्ययुक्तो जो वैष्णवो विष्णुभक्तिमान्। कार्तिक्यां सम्पठेद्रात्रौ शतमष्टोत्तरं क्रमात्। पीताम्बरधरो धीमान् सुगन्धि पुष्पचन्दनैः। पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च। राधाध्यानङ्कितो धीरो वनमाला विभूषितः। शतमष्टोत्तरं देवी पठन्नाम सहस्रकम्। चैत्रशुक्ले च कृष्णे च कुहुसंक्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात्। तुलसीमालया युक्तो वैष्णवो भक्तितत्परः। रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठन्नाम सहस्रं च ततः सिद्धिः प्रजायते। महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तरगता लक्ष्मीः समायाति न संशयः। त्रैलोक्ये च महादेवी सुन्दर्यः काममोहिताः मुग्धाः स्वयं समायान्ति वैष्णवं च भजन्ति ताः। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। गुर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिं। राजानो वश्यतां यान्ति किं पुनः क्षुद्रमानवाः। सहस्रनामश्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः। बंसीवटे चान्यवटे तथा पिप्पलकेऽथवा कदम्बपादतले च गोपालमूर्तिसन्निधौ यः पठेद् वैष्णवो नित्यं स जाति हरिमन्दिरम्। कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं। मया त्वयि वरारोहे प्रोक्तमेतत् सुदुर्लभम्। गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन शठाय पापिने चैव लम्पटाय विशेषतः। न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शिष्याय शान्ताय विष्णुभक्तिरताय च। गोदान ब्रह्मयज्ञादेर्वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेद्ध्रुवम्। मोहनं स्तम्भनं चैव मारणोच्चाटनादिकं यद्यद्वाञ्छति चित्तेन तत्तत्प्राप्नोति वैष्णवः। एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणं दत्त्वा दक्षिणां स्वर्णभूषणं तत आरम्भकर्तास्य सर्वं प्राप्नोति मानवः। शतावृतं सहस्रं च यः पठेद् वैष्णवो जनाः। श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति। न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित्। सर्पादि भूतयक्षाद्या नश्यन्ति नात्र संशयः। श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा। गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम्। ॐ इति श्री सम्मोहनतन्त्रे पार्वतीश्वर संवादे श्रीगोपालसहस्रनाम स्तोत्रं सम्पूर्णम्।